ललाटम् वीरभद्रो व्याच्चक्षुषे चोर्ध्वकेशभृत् भ्रूमध्यम् भूतनाथो व्यान्नासिकाम् वीरविग्रहः कपाले कर्णयुगलम् कन्धरम् नीलकन्धरः वदनम् भद्रकालीशो चुबुकम् चन्द्रखण्डभृत् करौ पाशकरः पातु बाहू पातु महेश्वरः ऊरुस्थलम् चोग्रदंष्ट्र आनन्दात्मा हृदम्बुजम् रुद्रमूर्तिर्नाभिमध्यम् कटिम् मे पातु शूलभृत् मूर्धानम् पञ्चमूर्धाव्यान्निटलम् निर्मलेन्दुभृत् कपोलयुग्मम् कापाली जिह्वाम् मे जीवनायकः स्वसद्वयम् पशुपतिर्लिङ्गम् मे लिङ्गरूपधृत् सर्वाङ्गुलीः सर्वनाथो नखान्मे नागभूषणः पार्श्वयुग्मम् शक्तिहस्तो सर्वाङ्ग